ओम नमो भगवते वासुदेवाय। षष्ठस्कन्ध दूसरो अध्याय। अथ द्वितीयोऽध्याय। श्रीशुकवाच एवं ते भगवद्दूता यमदूताभिभाषितम् उपधार्याथ तान् राजन् प्रत्याहुर्नयकोविदः। विष्णुदूता ऊचु अहो कष्टं धर्मदृशा मधर्म पृषते सभाम् यत्र दण्डे स्वभावेषु दण्डो यैर्द्रियते वृथा प्रजानं पितरो ये च शास्तारः साधवः समः यदि स्यात्तेषु वैषम्यं कम्यन्ति शरणं प्रजा यद्यदाचरति श्रेयान्नितर ततदीयते स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते यस्याङ्के शिर आदाय लोकस्वपिति निर्वृतः स्वयं धर्मम् अधर्मं वा नैवेद यथा पशुः स कथं निर्भितात्मानं कृतमैत्रमचेतनं विस्रम्भणीयो भूतानं स गृह्णो द्रोग्धुमर्हति अयं हि कृतनिर्वेशो जन्मकोट्यम् असाम् अपि यद्व्याजहारविवशो नाम स्वस्थेनं हरेः एतेनैव ह्यगुणस्य कृतं स्यादगनिष्कृतं यदा नारायणायेति जगाद चतुरक्षरं स्तेन सुरापो मित्रदृक् ब्रह्मः गुरुतल्पक स्त्रीराजा पितृगोहन्ता ये च पातकिनो परे सर्वेषाम् अप्यगवताम् इदमेव सुनिष्कृतं नाम व्याहरणं विष्णोर्यत तद्विषया मतिः न निष्कृतैरुदितैर्ब्रह्मवादिभिः तथा विशुद्ध्यतगवान् व्रतादिभिः यथा हरेर्नाम पदैरुदारितैस्तदुत्तमश्लोकगुणोपलम्बकं नैकान्तिकं तद्धिकृते विनिष्कृते मनः पुनर्धावति चेदसद्पते तत्कर्म निरारमविंशतां हरेर्गुणानुवाद खलु सत्त्वभावना अतैनमापनयत कृताशेषागनिष्कृतं यदसौ भगवन्नाम म्रियमाण समग्रहीत सांकेत्यं पार्यास्यं वास्तवं हेलनमेव वा वैकुण्ठनामग्रहणम् अशेषागारं विदुः पतितः स्खलितो भग्न सन्तष्टस्तप्त आहत हरिरित्यवसेनाः पुमन्नारति यातनां गुरूणां च लघूनां च गुरूणि च लघूनि च प्रायश्चित्तानि पापानां ज्ञात्वोक्तानि महर्षिभिः तैस्तान्यगानि पूयन्ते तपोदानजपादिभिः न धर्मजं तद्धृदयं तदपि साङ्घ्रिसेवया अज्ञानादथवा ज्ञानादुत्तमश्लोकनामयत् संकीर्तितमघं पुंसो दयेदो यथा नलः यथा गदं वीर्यतममुपयुक्तं यदृच्छया अजानतोऽप्यात्मगुणं कुर्यन्मन्त्रोऽप्युदारितः श्रीशुक उवाच त एवं सुविनिर्णीय धर्मं भागवतं नृप तं याम्यपाशान्निर्मुच्य विप्रमृत्युरमुमुचन् इति प्रत्युदिता याम्या दूताया त्वायमान्तिके यमराज्ञे यथा सर्वमाचचक्षुररिन्दम द्विजपाशाद् विनिर्मुक्तो गतभिः प्रकृतिं गतः भवन्ते शिरसा विष्णु किङ्करान्तर्शनोत्सवः तं विवक्ष्युमभिप्रेत्य महापुरुष किङ्करः सहसा पश्यत तस्य तत्रान्तर्दधिरे नग अजामिलोऽप्यथा कर्ण्य दूतानां यमकृष्णयो धर्मं भागवतं शुद्धं त्रैविध्यं च गुणाश्रयं भक्तिमान् भगवत्यासु महात्म्य श्रवणाधरे अनुतापोमान् आसीत् स्मरतो शुभमात्मनः अहो मे परमं कष्टम् अबुध अभिजितात्मनः येन विप्लावितं ब्रह्म वृषल्यं जायतात्मनः धिङ्मां विगर्हितं सद्भिर्दुष्कृतं कुलकज्जलं हित्वा बालं सतीं योऽहं सुरापाम् असतीम् अगां वृद्धावनाथौ पितरो नान्यबन्धु तपस्विनौ अहो मयाधुना त्यक्ता वकृतज्ञेन नीचवद सोऽहं व्यक्तं पतिष्यामि नरके वृषदारुणे धर्मघ्नः कामिनो यत्र विन्दन्ति यमयातनाः किमिदं स्वप्न आवस्मि साक्षात् दृष्टमयाद्भुतं क्व याता अद्यते इमं व्यकर्षन् पाशबाणयः अथ ते क्व गतः सिद्ध चत्वार चारुदर्शनः व्यमुचयन्नीयमानं बद्ध्वा पाशैरदो भुवः अथापि मे दुर्भगस्य विबुधोत्तमदर्शने भवितव्यं मङ्गलेन येनात्मा मे प्रसीदति अन्यथा म्रियमाणस्य नाशुचिर्वृषलीपतेः वैकुण्ठनामग्रहणं जिह्वा वक्तुं यारति क्व चाहं कितवः पापो ब्रह्मग्नो निरपत्रपः क्व च नारायणे ते तद्भगवन्नाम मङ्गलं सोऽहं तथा यतिष्यामि यत चित्तेन्द्रियानिलः यथा न भूय आत्मानं मन्दे तमसि मज्जये विमुच्य तमिमं बन्धमविद्याकामकर्मजं सर्वभूतसुहृच्छान्तो मैत्रकरुणात्मवान् मोचये ग्रस्तमात्मानं योषिन्मय्यात्ममायया विक्रीडितो ययैवाहं क्रीडामृगैवादमः ममाहमिति देहादो हित्वा मिथ्यार्थधीर्मतिं दास्ये मनो भगवती शुद्धं तत्कीर्तनादिभिः श्रीशुक उवाच इति जातसुनिर्वेदः क्षणसङ्गेन साधुषु गङ्गाद्वारमुपेयाय मुक्तसर्वानुबन्धन स तस्मिन् देवसदन आसीनो योगमाश्रितः प्रत्याहृतेन्द्रियग्रामो युयोजमनात्मनि
ततो गुणेभ्य आत्मानं वियुज्यात्मसमाधिना युयुजे भगवद्धाम्नि ब्रह्मण्यनुभवात्मनि यर्युपारतधीस्तस्मिन् अद्राक्षित् पुरुषान् पुरः उपलभ्योपलब्धान् प्राक् पवन्ते शिरसा द्विजः हित्वा कलेवरं तीर्थे गंगायां दर्शनादनु सद्य स्वरूपं जगृहे भगवत्पार्श्ववर्तिनां साकं विहाय सा विप्रो महापुरुष किङ्करैः ऐमं विमानमारुह्य ययो यत्र श्रियःपतिः एवं स विप्लावित सर्वधर्मा दास्यापति पतितो गर्ह्यकर्मणा निपात्यमानो निरये हतव्रत सद्यो विमुक्तो भगवन्नाम गृह्णन् नात परं कर्म निबन्ध कृन्तनं मुमुक्षतं तीर्थपदानुकीर्तनात् न यत् पुनः कर्मसु सज्जते मनोरज तमोभ्यं कलिलं ततोऽन्यथा य एवं परमं गुह्यमितिहासमगापहं शृणुयात् श्रद्धया युक्तो यस्य भक्त्यानुकीर्तयेत् न वै स नरकं याति नेक्षितो यमकिङ्करैः यद्यप्यमङ्गलो मर्त्यो विष्णुलोके महीयते म्रियमाणो हरेर्नाम गृह्णन् पुत्रोपचारितम् अजामिलोऽप्यगाद्धाम किं पुनः श्रद्धया गृह्णन् म्रियमाणो हरेर्नाम गृह्णन् पुत्रोपचारितम् अजामिलोऽप्यगाद्धाम किं पुनः श्रद्धया गृह्णन् हरि ओं तत्सदिति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे जामिलोपाख्याने द्वितीयोऽध्यायः। हरये नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। पुराणपुरुषोत्तमाय नमः। श्री कृष्णचन्द्र भगवान को, राधा दामोदर भगवान को, लक्ष्मी नारायण भगवान को, भक्त और भगवान को, राष्ट्रदेव पशुपतिनाथ भगवान को। जय जय नारायण।